ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇದು ಧನುರ್ಮಾಸದ ಅತ್ಯಂತ ಶುಭ ದಿನ, ಏಕೆಂದರೆ ಇವತ್ತು ಪುಷ್ಯಮಾಸದ ಮೊದಲನೇ ದಿನ ಮತ್ತು ಈ ದಿನ ಎರಡು ಶುಭಯೋಗಗಳಾದ ವೃದ್ಧಿಯೋಗ ಹಾಗೂ ಧ್ರುವಯೋಗಗಳು ಒಟ್ಟಿಗೆ ಬಂದಿವೆ. ಈ ಶುಭ ಮತ್ತು ಶಕ್ತಿಶಾಲಿ ದಿನ ನಾವು ಅತ್ಯಂತ ಶುಭವಾದ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಇದು ತುಳಸಿ ತಾಯಿಯ ಮಂತ್ರ ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಪಾಂಡುರಂಗ ದೇವರ ಮಹಾನ್ ಭಕ್ತರಾದ ಪುಂಡರೀಕರು ಬರೆದಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದರೆ ಸಮಸ್ತ ಸನ್ಮಂಗಳ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ, ಪಾಪಕರ್ಮಗಳು ನಾಶವಾಗುತ್ತವೆ, ಎಲ್ಲಾ ದೇವರ ಮಂತ್ರ ಕೇಳಿದ ಫಲ ಸಿಗುತ್ತದೆ, ತಾಪತ್ರಯಗಳು ದೂರವಾಗುತ್ತವೆ, ಆಪತ್ತುಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ, ಉತ್ತಮ ಆರೋಗ್ಯ ಭಾಗ್ಯ ಲಭಿಸುತ್ತದೆ ಮತ್ತು ಸಮೃದ್ಧಿಯೂ ದೊರೆಯುತ್ತದೆ. ವೃದ್ಧಿಯೋಗದಿಂದ ಚುರುಕು ಬುದ್ಧಿ, ಗೆಲುವು ಮತ್ತು ಏಳಿಗೆ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಧ್ರುವಯೋಗದಿಂದ ಮನಸ್ಸು ಶಾಂತವಾಗುತ್ತದೆ, ಶಾರೀರಿಕ ಬಲ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಬದುಕಿನಲ್ಲಿ ಏಳಿಗೆ ಕಂಡುಬರುತ್ತದೆ, ದೀರ್ಘಾಯುಷ್ಯ ದೊರೆಯುತ್ತದೆ, ಕೀರ್ತಿ ಲಭಿಸುತ್ತದೆ ಮತ್ತು ಸಮಾಜದಲ್ಲಿ ಉತ್ತಮ ಸ್ಥಾನಮಾನ ದೊರೆಯುತ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ವೃದ್ಧಿಯೋಗದ ಅಧಿಪತಿ ದೇವರು ಯಾರು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಎ ಸೂರ್ಯ ದೇವರು. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ರಘು ಕೆ ಭಟ್. ರಘು ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಪುಷ್ಯ ಅನ್ನುವುದು ಏನು? ಎ ನಕ್ಷತ್ರ, ಬಿ ಮಾಸ, ಸಿ ಎರಡು, ಡಿ ರಾಶಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಪುಂಡರೀಕಕೃತ ಶ್ರೀ ತುಳಸಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳ್ವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ತುಳಸಿ ಮಾತೆ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನ್ ಇಂದ ಕುಂಕುಮದ ಡಬ್ಬಿಯನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಕುಂಕುಮದ ಡಬ್ಬಿಯನ್ನು ಖರೀದಿಸಬಹುದು. कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्द ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. तुलस्या नापरं किञ्चित् दैवतं जगतीतले, यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले, यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले, यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले, यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले, यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले, यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले, यथा पवित्रितो लोके। विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चित् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत्। दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले। यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः तुलस्यां सकला देवा। वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः। तुलस्या नापरं किञ्चेत् दैवतं जगतीतले यथा पवित्रितो लोके विष्णुसङ्गेन वैष्णवः। तुलस्यां सकला देवा वसन्ति सततं यतः।